नमः सर्वेभ्यः। अस्माकं समासवर्गे भवतां सर्वेषां स्वागतम्। अस्माकं विषयः अस्ति नै प्रवृत्तयः इत्यत्र गतिसमासस्य अध्ययनं जायमानमस्ति। तर्हि न श्रूयते भगिनि। न श्रूयते वा? किमर्थं? श्रूयते भगिनि। पुनः आगच्छतु वंशी भगिनी। तर्हि अत्र अस्माकं विषयः अस्ति नै प्रवृत्तयः, तत्र गतिसमासस्य विषये अध्ययनं जायमानम् अस्ति। गतिसमासः गतिश्च इति सूत्रेण गतिसंज्ञा जायते। तत्र प्रादीनां क्रियायोगे गतिसंज्ञा भवति गतिश्च इति सूत्रेण। तादृशप्रादेः कृदन्तेन सह समासः गतिसमासः, तादृशसमासः कुगतिप्रादयः इति सूत्रेण भवति। तर्हि अस्माभिः दृष्टं यत् गतिसंज्ञा न केवलं गतिश्च इत्यनेन भवति, तत्र तु प्रादेः गतिसंज्ञा भवति गतिश्च इत्यनेन, परन्तु अन्यशब्दानामपि गतिसंज्ञा भवति। तत्र एकं सूत्रम् अस्माभिः दृष्टमासीत्, ऊर्यादि च्वी डाचश्च इति सूत्रं। तर्हि तत्र ऊर्यादयः च्वी प्रत्यान्तशब्दाः डाच् प्रत्यान्तशब्दाः एतेषां कृब्वस्ति योगे गतिसंज्ञा भवति। तर्हि इदानीं तत्र ऊर्यादीनां तत्र कथं भवति इति अस्माभिः दृष्टम्। ऊर्यादिगणे ये शब्दाः सन्ति तेषां कृदन्तप्रातिपदिकेन समासः ऊरीकृत्य इत्यादिकम् अस्माभिः दृष्टम्। इदानीं द्वितीयमस्ति च्वीप्रत्यान्तशब्दः। च्वीप्रत्यान्तशब्दानामपि कृब्वस्ति योगे गतिसंज्ञा भवति। यदा गतिसंज्ञा भवति तदानीं गतिसमासः अपि भवति कुगतिप्रादयः इत्यनेन। तर्हि च्वीप्रत्ययान्तानां गतिसंज्ञा भवति। तर्हि इदानीं च्वीप्रत्ययस्य विधानं केन सूत्रेण भवति इति अस्माभिः प्रथमतया अवगन्तव्यं। तदानीमेव समासं कर्तुं शक्नुमः। यतोहि च्वीप्रत्ययस्य विधानानन्तरम् अन्यत् पदम् अस्ति चेत् तदानीं समासः जायते। तर्हि च्वीप्रत्ययः केन सूत्रेण जायते इति चेत् अभूततद्भावे कृब्वस्ति योगे सम्पत्त्यकर्तरि च्विः इति सूत्रेण जायते। तर्हि इदानीं किं विजयलक्ष्मी भगिनी पठति वा सूत्रम् एकवारं? मया किञ्चित् तत्र परिष्कृतम्, इत्युक्ते सामान्यतया समानमेव परन्तु परिष्कृतम्। इदानीम् अत्र पुनः एकवारम् आरम्भतः पश्यामः। तत्र भगिनी पठति वा? आं भगिनि। अभूततद्भावे कृब्वस्ति योगे सम्पद्यकर्तरि च्विः। पञ्चमाध्यायस्य चतुर्थपादस्य 50तमं सूत्रम्। अभूततद्भावे गम्यमाने सति अर्थात् विकारप्राप्तिः यस्याः प्रकृतेः जायते तादृशप्रकृतिः विकारवाची शब्दः वर्तते। तस्मात् शब्दात् विकल्पेन स्वार्थे च्वी प्रत्ययः भवति। यदि कृ भू अस् इति एतैः धातुभिः योगः वर्तते। सम्पद्यकर्तरि वर्तमानात् प्रातिपदिकात् अभूततद्भावे गम्यमाने कृभ्वस्तिभिः कृ भू अस्ति धातुभिः योगे च्विः प्रत्ययो भवति। कारणस्य विकाररूपेण अभूतस्य तदात्मना भावः अभूत तद्भावः। कारणस्य विकाररूपेण अभूतस्य तदात्मना भावः अभूत तद्भावः। कारणम् इत्युक्ते प्रकृतिः, तस्यैव उत्तरम् अवस्थान्तरम्। स्क्रीन् रिफ्रेश् करोतु भगिनि। मम स्क्रीन् तः पठति वा? सम्पद्यतेः कर्ता सम्पद्यकर्ता इति न दृश्यते, पश्यति वा? ओ, भवत्याः स्क्रीन् तः पठामि वा? अस्तु। नो चेत् भवत्याः स्क्रीन् रिफ्रेश् कृत्वा पठतु। कृतवती। कारणस्य विकाररूपेण किं प्रथमतः पठति वा? यतोहि बहूनि वाक्यानि तत्र न पठितानि भवति। अस्तु। विकारात्मताम् अभूततद्भावे कृभ्वस्ति योगे सम्पद्यकर्तरि च्विः। विकारात्मतां प्राप्नुवत्यां प्रकृतौ
वर्तमानात् विकारशब्दात् स्वार्थे च्विर्वा स्यात् करोत्यादिभिर्योगे अभूत तद्भावे गम्यमाने सति अर्थात् विकारं प्राप्नोति यत्र प्रकृतिः तत्र वर्तमानात् विकारवाचकशब्दात् स्वार्थे विकल्पेन च्वि प्रत्ययः भवति यदि कृ भू अस् इति एतैः धातुभिः सह योगः स्यात्। अर्थात् यदा काचित् प्रकृतिः स्वस्वरूपं त्यक्त्वा किमर्थं स्वस्वरूपं भगिनि स्वस्वरूपं त्यक्त्वा विकारं प्राप्नोति तदा तस्य भावः अभूततद्भावः इति कथ्यते। यः विकारं सूचयति तस्मात् परं स्वार्थे विकल्पेन च्वि प्रत्ययः विधीयते यथा यदि कृ भू अस् धातुभिः सह योगः भवति। अभूततद्भावार्थः नाम यः यथा नास्ति तथा सः भवति। कारणस्य विकाररूपेण अभूतस्य तदात्मना भावो अभूततद्भावः भावः अभूततद्भावः सम्पद्यते कर्ता सम्पद्य कर्तरि वर्तमानात् प्रातिपदिकात् सम्यक्तया पठतु सम्पद्य कर्तरि सम्पद्यतेः कर्ता अत्र तु सम्पद्य कर्तरि इत्येव अस्ति भगिनि। तस्मात् पूर्वं यद् वाक्यमस्ति सम्पद्यतेः कर्ता सम्पद्य कर्ता तत् पठितवती। सम्पद्य कर्तरि न भगिनि सम्पद्यते कर्ता इति भवती पठितवती तथा नास्ति सम्पद्यतेः कर्ता सम्पद्यकर्ता सम्पद्यकर्तरि वर्तमानात् प्रातिपदिकात् अभूततद्भावे गम्यमाने कृभ्वस्तिभिः कृ भू अस्ति धातुभिः योगे च्विः प्रत्ययो भवति। कारणं प्रकृतिः कारणम् इत्युक्ते प्रकृतिः तस्यैव उत्तरम् अवस्थान्तरं विकारः। तेन विकाररूपेण अभूतस्य अजातः इत्यर्थः। अभूततद्भावः इत्यत्र जन्म इत्यर्थः। कृ धातोः ग्रहणात् त्रयाणां कृ भू अस् धातूनाम् अर्थः जन्म इति भवति। तदात्मना भावः इत्यत्र तच्छब्देन विकारः परामृश्यते। आत्मा इत्युक्ते स्वभावः तेन विकारात्मा अभूततद्भावः इति अर्थः भवति। यत्र प्रकृतिर्न विवक्ष्यते तत्र प्रत्ययः न भवति। यथा शुक्लं करोति इति प्रत्युदाहरणम्। अस्मिन् उदाहरणे प्रकृतिः नास्ति इत्यतः च्वि इति प्रत्ययः अपि न भवति। तच्छब्देन प्रकृतिविकारयोः अभेदविवक्षा प्रतिपाद्यते। तेन यत्र प्रकृतिः विकाररूपम् आपद्यमाना तस्माद् अभिन्ना विवक्ष्यते तत्रैव प्रत्ययो भवति न तु यत्र कारणतः कार्यस्य भेदो विवक्ष्यते। Only when the effect is seen as non-different from the cause, the pratyaya applies, not when the effect is distinct from the cause. यत्र तु भेदः यथा पटं करोति इति न तत्र प्रत्ययः भवति। अर्थात् वस्त्रात् पटः भिन्नः वर्तते। कृश्च भूश्च अस्तिश्च तेषाम् इतरेतरयोगद्वन्द्वः कृभ्वस्तयः तेषां कृभ्वस्तीनां तेषां योगः कृभ्वस्ति योगः तस्मिन् कृभ्वस्ति योगे सम्पदनं सम्पद्यः तस्य कर्ता सम्पद्यकर्ता।
तस्मिन् सम्पद्य कर्तरि कृभ्वस्ति योगे सप्तम्यन्तं सम्पद्य कर्तरि सप्तम्यन्तं च्विः प्रथमान्तं त्रिपदम् इदं सूत्रम् प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः इत्येतेषाम् अधिकारः अनुवृत्तिसहितसूत्रम् अभूत तद्भावे सम्पद्य कर्तरि ज्ञाप्रातिपदिकात् प्रत्ययः परश्च च्विः तद्धिताः कृभ्वस्ति योगे। सूत्रं च्वि प्रत्ययस्य विधानार्थं सूत्रम् अभूत तद्भावे कृभ्वस्ति योगे सम्पद्य कर्तरि च्विः इति। अत्र बहु किमपि अस्ति। विकारात्मतां प्राप्नुवत्यां प्रकृतौ वर्तमानात् विकारशब्दात् स्वार्थे च्विर्वा स्यात् करोत्यादिभिर्योगे। अत्र निमित्तं परनिमित्तम् अस्ति कृ भू अस् इति त्रिभिः धातुभिः सह योगे एव च्वि प्रत्ययः भवति। अतः तद् परनिमित्तमस्ति। अत्र विकारात्मतां प्राप्नुवत्यां प्रकृतौ, अत्र प्रकृति इति अस्ति। प्रकृति इत्यस्य यदा विकारः भवति अपि च विकारात् परं वर्तमानात् विकारशब्दात् स्वार्थे चिह्न तदा किं भवति, प्रकृतिः स्वस्वरूपं त्यक्त्वा विकारं प्राप्नोति। एवं सति प्रकृतौ यद् न आसीत् इदानीम् अभवत् इति कृत्वा, यद् विकारं न आसीत् इदानीं तद् विकारः अभवत् इति कृत्वा प्रकृतौ वर्तमानात् विकारशब्दात् स्वार्थे च्वि प्रत्ययः स्यात्। यदा एवं विकारः भवति तदा प्रकृतेः च्वि प्रत्ययस्य योगे भिन्नरूपं भवति। तद् प्रत्ययः कस्मात् च्वि प्रत्ययः विधीयते? प्रकृतौ प्रकृतिना सह न, प्रकृतौ यः विकारः जातः तत्र अस्तु प्रकृतौ यद् विकारः अभवत् तस्य शब्देन सह तेन शब्देन सह च्वि प्रत्ययः विधीयते। कथम् इति पश्यामः इदानीं। अपि च तदा न भवति इत्यपि भवत्याः अत्र दत्तमस्ति। पूर्वम् अत्र एकं वक्तव्यं भगिनि, अत्र वा भवति विकल्पेन भवति, अतः व्यस्तप्रयोगः अपि शक्यते। शक्यते, विकल्पेन भवते। च्वि प्रत्ययः तु विकल्पेन एव विधीयते, व्यस्तप्रयोगः अपि साधु। अपि च अत्र कारणस्य विकाररूपेण अभूतस्य तदात्मना भावः अभूत तद्भावः। सूत्रे अभूत तद्भावः इति पदमस्ति। तस्य अर्थः किम् इति चेत् कारणः इत्युक्ते प्रकृतेः विकाररूपेण अभूतस्य तदात्मना भावः अभूत तद्भावः इत्युक्ते प्रकृति यथा न आसीत् इदानीं विकारः भूत्वा तस्य नूतन रूपम् अभवत्। अतः यद् न आसीत् इदानीम् अस्ति, तस्य अभूत तद्भावः इति। सम्यक् वा भगिनि? पूर्वं यत् न आसीत्
यद् विकारः न आसीत् इदानीं तस्य विकारः अभवत् इति कृत्वा अभूत तादृशः रूपं तादृशं रूपम् अभूत तद्भाव तादृशः रूपः अभूत तद्भावः इति उच्यते आमां सम्यक् समीचीनम् अस्तु यः यथा नासीत् तथा सः भवति इदानीं तत्र विकारः इदानीं अस्तु अपि च सम्पद्यते कर्ता सम्पद्यकर्ता अत्र सम्पद्यकर्ता कः इति चेत् कः सम्पद्यकर्ता प्रकृति एव सम्पद्यते खलु भगिनि आं प्रकृतिः एव सम्पद्यकर्ता सम्पद्यते सो प्रकृति एव सम्पद्यकर्ता अत्र भगिनी एकक्षणं तत्र सम्पद्यतेः इति वस्तुतः तिङन्तपदं तत्र कथम् अस्ति सम्पद्यतेः इति सुबन्तरूपम् इति चेत् तत्र सौत्रप्रयोगः इति वक्तव्यं तावदेव सम्पद्यतेः इति अस्तु तद् सूत्रे तिङन्तपदमस्ति सम्पद्यतेः इत्युक्ते यः सम्पादनं करोति इति यः कर्ता सः सम्पादनं करोति सम्पद्यतेः कर्ता सम्पद्यकर्ता अत्र सम्पद्यकर्तरि वर्तमानात् प्रातिपदिकात् अभूत तद्भावे गम्यमाने कृ भू अस्ति इति धातुभिः योगे च्विप्रत्ययः भवति कस्य भवति विकारशब्दस्य च्विप्रत्ययः भवति इदानीं च्विप्रत्ययः कदा न योक्तुं शक्यते इति अपि अत्र लिखितमस्ति यदि वयं वदामः तस्मात् पूर्वं तत्र कारणं प्रकृतिः विकारः इत्युक्ते उत्तरावस्था तेन विकाररूपेण अभूतः इत्युक्ते विकाररूपेण एतावता न प्राप्तः अजातः विकाररूपेण एतावता न जातः इदानीं तादृशभावः जायते इति कृत्वा अभूत तद्भावः तर्हि अभूत तद्भावः अत्र कृ भू अस् इति त्रयः धातवः सन्ति भू अस् इति तयोः अर्थः अस्ति सत्ता सत्ता इति अर्थः कृ इति धातोः अर्थः अस्ति करोति तर्हि अत्र अभूत तद्भावः इत्यत्र कः अर्थः विवक्षितः इति चेत् कृ धातोः योगः वर्तते इति कृत्वा त्रयाणामपि जन्म इति अर्थः न तु सत्ता सत्ता इत्युक्ते केवलम् एक्सिस्टेन्स् इति अर्थः तादृश अर्थः अत्र न विवक्षितः सत्ता इति अर्थः न विवक्षितः अत्र अर्थः अस्ति करोति अथवा जन्म इति अर्थः नूतनजन्म अस्तु अस्तु नूतन प्रकृतेः जन्म भवति प्रकृतेः नूतनरूपं जायते इति वा आमां तदेव अस्तु अत्र भू अस् त्रयाणाम् अपि समानम् अर्थः इति वा जन्म इति एव अर्थः सर्वदा आमाम् इत्युक्ते अत्र कृ धातोः योगः वर्तते भू अस् कृ धातोः अर्थः अस्ति करोति भू धातोः अस् धातोः अर्थः अस्ति सत्ता तर्हि इदानीं त्रयाणां योगः अस्ति तर्हि कुत्र साम्यं भवितुम् अर्हति इति चेत् जन्म इति अर्थे एव त्रयाणामपि साम्यम् इति कृत्वा अत्र कृ धातोः योगः वर्तते इति कृत्वा त्रयाणामपि जन्म इति अर्थः इदानीम् अशुक्लः घटः शुक्लः भवति अत्र भू धातुः अस्ति खलु तर्हि भवति इत्यत्र एक्सिस्टेन्स् इति अर्थः नास्ति भवति इत्यत्र जन्म प्राप्यते अशुक्लः घटः इदानीं शुक्लरूपं प्राप्नोति इति अर्थः सत्यम् अपि च तदात्मना भावः इत्यत्र तत् शब्देन विकारः परामृश्यते तत् इत्युक्ते कुत्र अस्ति तत् इति अभूत तद्भावे तत्र अस्तु तद् इत्यस्य अर्थः भवति विकारः इति आत्मा इत्युक्ते स्वभावः तेन विकारात्मा
तस्य अर्थः भवति अभूततद्भावः इति। अत्र अभूततद्भावः इत्यत्र तद् शब्दः वर्तते। अभूतः इत्युक्ते एतावता न जातः इत्यर्थः, तद्भावः इत्युक्ते विकारात्मा इत्यर्थः। इदानीं विकारात्मनः भावः, तर्हि पूर्वं यः अभूतः आसीत् इदानीं विकारात्मभावं प्राप्नोति इत्यर्थः। तद्भावः नाम विकारात्मा इत्यर्थः। इदानीं कार्यं प्रचलति इति अर्थे अस्ति खलु, कार्यं आम् इदानीं जायमानम् अस्ति इति, जायमानम् अस्ति। अपि च यदि वाक्यम् एवमस्ति शुक्लं करोति इति, तदा च्विप्रत्ययस्य योगः न भवति, यतोहि अत्र प्रकृतेः विकारः न दृश्यते एव। शुक्लं करोति इति प्रत्युदाहरणे प्रकृति कथम् आसीत्, तस्य इदानीं कीदृशः विकारः जायते इत्यस्य अत्र किं भावः न दृश्यते। अतः अत्र च्विप्रत्ययस्य योगः न भवति। अपि च इत्युक्ते शुक्लम् इत्यत्र कुत्रचित् विकारः जायते इति ज्ञायते। शुक्लं करोति इत्यत्र पूर्वं किम् आसीत् इति न जानीमः, परन्तु शुक्लं करोति इति वयम् अवगच्छामः। परन्तु कुत्र किं कथम् आसीत्, पूर्वम् अशुक्लम् आसीत् वा अथवा पूर्वमपि शुक्लम् आसीत् वा पुनः शुक्लं करोति वा इति कथं जानीमः खलु। अतः तत्र प्रकृतेः विवक्षा नास्ति इति कृत्वा तत्र प्रत्ययः न भवति। यत्र स्पष्टता नास्ति तत्र न भवति। प्रकृतेः पूर्वं कथम् आसीत् अपि च कथं विकारः भवति इति सम्पूर्ण किम् इन्फर्मेशन् भवति चेदेव च्विप्रत्ययस्य योगः भवति। अपि च तेन यत्र प्रकृतिः विकाररूपम् आपद्यमाना तस्मात् अभिन्ना विवक्ष्यते, तत्रैव प्रत्ययः भवति, न तु यत्र कारणतः कार्यस्य भेदः विवक्ष्यते। एतत् आङ्ग्लभाषायाम् अपि भवत्याः लिखितमस्ति। अतः the pratyaya applies only when the effect is distinct from the cause. अतः केवलं शुक्लं करोति। when the effect is not distinct, when the effect is not distinct, when the effect is इत्युक्ते अत्र not distinct इत्युक्ते अत्र प्रकृतिः वर्तते, तस्यामेव प्रकृतौ विकृतिः जायते खलु। विकृतिः अपि च प्रकृतिः अनयोः अभेदः अस्ति। यत्र प्रकृतिः अस्ति तत्रैव विकृतिः अपि अस्ति खलु, तत्रैव विकारः अपि अस्ति। इदानीम् अशुक्लरूपेण घटः वर्तते, तत्रैव शुक्लरूपेण वर्तते इति कृत्वा प्रकृतिविकृत्योः अभेदः इति वदामः। इत्युक्ते अत्र घटः प्रकृतिः, तत्र अशुक्लरूपं वर्तते, परन्तु पटे शुक्लरूपं जायते चेत् तत्र स्वीप्रत्ययः न भवति, तत्र एकस्मिन्नेव भवेत्, अधिकरणं समानं भवेत्। अतः एव अभेदः इति वयं वदामः। सत्यं सत्यम्। अत्र पटं करोति इति यदि वयं वदामः, तत्र पटं कस्य स्थाने आगतं भगिनि? इत्युक्ते वस्त्रम् इत्युक्ते पटः इत्युक्ते तत्र क्षम्यतां, तत्र वस्त्रात् इति न, वस्त्रम् इत्युक्ते तत्र किं क्लात् इति अर्थः खलु। आम्। अथवा न इत्युक्ते तत्र किं वदामः तत्र यान् किं वदामः, यान् इत्यस्य वस्त्रमेव वदामः। तन्तुतः पटः भिन्नः खलु। सत्यं, रा मेटीरियल् तन्तु। तन्तुतः पटः भिन्नः इति कृत्वा तत्र पटं करोति इति वदति चेत् तत्र अपटं पटं करोति इति अत्र तादृशविवक्षा नास्ति खलु। यत्र भेदः दृश्यते, तत्र तन्तुः भिन्नः पटः भिन्नः इति यथा भेदः दृश्यते तत्र स्वीप्रत्ययः न भवति। अस्तु, भवती मृत्तिका उपयुज्य घटं
भवति तत्र मृत्तिका अपि च घटम् इत्यनयोः साम्यं नास्ति। एतत्तु रा मेटीरियल् अस्ति, तत् फिनिश् प्रोडक्ट् अस्ति इति तत्र च्वि प्रत्ययः न भवति इति अर्थे अत्र पटं करोति। तत्र मृत्तिका अपि च घटः कथं वयं वदामः चेत् यथा तत्र अकुम्भं कुम्भं करोति इति वदति चेत् तत्र भवति, अकुम्भं कुम्भं करोति इति वदति चेत् तत्र भवति। इदानीम् अत्र मृत्तिका अपि च घटः तत्र कथं वदति वाक्यं? मृत्तिका इत्यस्य तु कथं वक्तव्यम् इति वा? किम् उक्तवती? मृत्तिका अपि च घटः अनयोः भेदः अस्ति इति उक्तवती खलु? मृत्तिका इति रा मेटीरियल् अस्ति, एवमेव तन्तुपटस्य रा मेटीरियल् अस्ति। अपटं पटं करोति इति सम्यक् इति वदति वा? अघटं करोति इति अघटं घटं करोति इति सम्यक्, अकुम्भं कुम्भं करोति इति सम्यक्, तत् सम्यक्। एवं वा? तर्हि अपटं पटं करोति इत्यपि सम्यक् एव खलु? अपटं सपटं करोति इति सम्यक्, परन्तु अत्र किम् अस्ति इति चेत् केवलं पटं करोति इति वदति, तेन वाक्येन कथम् अवगच्छामः? अपटम् एव पटं करोति इति कथम् अवगच्छामः? तत्र तन्तुः पटरूपेण परिवर्तयते इति तत्र अवगन्तुं शक्यते खलु? सत्यं सत्यं। केवलं पटं करोति इति वाक्यं समीचीनं नास्ति इति भवती वदति। तत्र च्वि प्रत्ययस्य योगः न। केवलं पटं करोति इति वदति चेत् तत्र स्पष्टता नास्ति वाक्ये। तत्र किं तत्र तन्तुतः पटं करोति इति अर्थबोधः तथा सामान्यतया अवगच्छामः खलु? तेन अर्थेन तत्र च्वि प्रत्ययः न भवति, यतोहि तत्र तन्तुः इति भिन्नः अस्ति, पटः इति भिन्नः अस्ति, तेन च्वि प्रत्ययः तत्र प्रकृतिविकृत्योः अभेदः इति न बुध्यते, अतः तत्र न भवति। सत्यम्। अस्तु अस्तु। अर्थात् वस्त्रात्, अत्र वस्त्रात् इत्युक्ते तन्तुतः इति स्वीकृतं, मया इदानीं परिष्कृतं। तन्तुतः पटः भिन्नः वर्तते। कृश्च भूश्च अस्तिश्च तेषां एतत्तु कृभ्वस्ति योगे इति पदस्य समाससन्धि कथम् इति। अत्र कृ भू अस्ति इति एतेषाम् इतरेतरद्वन्द्वः कृभ्वस्तयः, तेषां कृभ्वस्तीनां, तेषां योगः कृभ्वस्तियोगः, तस्मिन् कृभ्वस्ति योगे इति पदम्। सम्पदनं सम्पद्यः, तस्य कर्ता सम्पद्यकर्ता, तस्मिन् सम्पद्यकर्तरि, अपि च कृभ्वस्ति योगे इति सप्तम्यन्तं, सम्पद्यकर्तरि इत्यपि सप्तम्यन्तं, च्विः प्रथमान्तं। त्रिपदम् इदं सूत्रम्। अपि च प्रत्ययपरश्च ज्ञाप्रातिपदिका तद्धिताः एतेषाम् अधिकारः अस्ति। अनुवृत्तिसहितसूत्रम् अभूत तद्भावे अभूत तद्भावे इत्यपि सप्तम्यन्तं वा भगिनि? आम् अवश्यं। सो अभूत तद्भावे सम्पद्यकर्तरि ज्ञाप्रातिपदिकात् प्रत्ययः परश्च च्विः तद्धिताः कृभ्वस्ति योगे इति अनुवृत्तिसहितसूत्रम्। अतः प्रकृतेः विकारः अपि प्रकृति कथमासीत्, तस्य विकारानन्तरं कथं भवति इति यदा स्पष्टः जायते तदा एव च्वि प्रत्ययस्य योगः भवितुम् अर्हति। इत्युक्ते अत्र अभूत तद्भावे सम्पद्यकर्तरि न्याप्रातिपदिकात् प्रत्ययः परश्च च्वि तद्धिताः कृभ्वस्ति योगे इत्यस्मिन् प्रत्येकं पदं नीत्वा कथं वयं वक्तुं शक्नुमः इति चेत् सम्पद्यकर्तरि इन्दसम्पद्यकर्ता
यः पूर्वं यथा नासीत् इदानीं तादृशभावं यः प्राप्यमानः वर्तते कर्ता तस्मिन् कर्तरि अभूततद्भावः गम्यते अभूततद्भावे गम्यमाने सति अभूततद्भावः विकारः ज्ञायते चेत् तदानीं तत्र विकारप्रातिपदिकात् यः कोऽपि विकारवाची शब्दः तादृशप्रातिपदिकात् स्वीप्रत्ययः भवति विकल्पेन कृब्वस्ति योगे। अत्र वस्तुतः इदं सूत्रं सतिसप्तमी अत्र वस्तुतः समर्थात् प्रथमात् वा इति एकम् अधिकारसूत्रमस्ति तस्मात् वा इत्यस्य अनुवृत्तिः अत्रापि भवति अतः विकल्पेन अपि योजयामि विकल्पेन इति अत्र वा इति अपि लेखनीयम्। अस्तु अत्र अवगतं वा अथवा पुनः एकवारं वक्तव्यं वा वदतु अरुणा भगिनी अवगतं वा पुनः वदतु भगिनी एकवारम्। ओके ओके तर्हि अत्र अभूततद्भावे कृब्वस्ति योगे सम्पद्यकर्तरि च्विः इति सूत्रमस्ति। तर्हि प्रथमं किम् उक्तम् इति चेत् विकारात्मतां भगिनी किञ्चित् म्यूट् करोतु विकारात्मतां प्राप्नुवत्यां प्रकृतौ वर्तमानात् विकारशब्दात् स्वार्थे च्विः वा स्यात् करोत्यादिभिः योगे। तर्हि इदानीं तत्र काचित् प्रकृतिः अस्ति तत्र तस्यां प्रकृत्यां विकारः जायमानः अस्ति पूर्वं यादृशरूपं नासीत् इदानीं तादृशरूपं सा प्रकृतिः प्राप्यमाना वर्तते। तदानीं तत्र किं भवति इति चेत् यः विकारवाची शब्दः वर्तते तस्मात् च्वी प्रत्ययः भवति विकल्पेन कृबु अस् इति धातुभिः योगः यदा वर्तते। तर्हि इदानीम् अत्र उदाहरणार्थम् अशुक्लः घटः शुक्लः सम्पद्यते तर्हि घटः एव प्रकृतिः। तर्हि घटे पूर्वं शुक्लरूपं नासीत् अशुक्लः आसीत् तर्हि इदानीं तदेव सः घटः या प्रकृतिः वर्तते तत्र विकारः जायमानः अस्ति प्रकृतिः विकारतां प्राप्नोति। इदानीं तादृशसन्दर्भे अत्र विकारवाची शब्दः वर्तते शुक्लः एव नूतनरूपं विकारः अस्ति तादृशविकारवाची शब्दात् स्वीत् प्रत्ययः विकल्पेन भवति यदा कृ भु अस् इति एतेषां धातूनां योगः वर्तते। अत्र कृ भु अस् इति धातोः अर्थः अस्ति जन्म इति अर्थः अस्ति। तर्हि सूत्रे अभूततद्भावे कृब्वस्ति योगे सम्पद्य कर्तरि च्विः अत्र किं प्रकृतिविकृतयोः अभेदः इति कथं जानीमः इति चेत् सम्पद्य कर्तरि इत्यनेन जानीमः। यः कर्ता वर्तते तत्र एव कश्चन किञ्चित् रूपं वर्तते तत्र एव तस्य रूपस्य परिवर्तनमपि भवति। तत्र प्रकृतिः अपि च विकृतिः द्वयमपि एकत्र सम्पद्यकर्तरि। तर्हि सम्पद्यकर्तरि अभूततद्भावः इत्युक्ते यादृशरूपं पूर्वं नासीत् इदानीं विकारः जायमानः अस्ति तस्मिन् सम्पद्यकर्तरि एतादृशभावः अस्ति इति यदा वयं जानीमः पूर्वं यादृशरूपं नासीत् इदानीं तादृशरूपं जायमानम् अस्ति इति यदा वयं जानीमः सम्पद्यकर्तरि तदानीं कृब्वस्ति योगः अपि वर्तते। कृ भु अस् इति धातोः योगः इति धातूनां योगः अपि वर्तते। तदानीं विकारवाची शब्दः यः विकारः प्रकृतौ जायमानः अस्ति तादृशविकारवाची शब्दः यः अस्ति तस्मात् च्वी प्रत्ययः विकल्पेन भवति कृब्वस्ति योगे। मूलसूत्रार्थः अवगतः वा? अवगतं भगिनि धन्यवादः। तर्हि इदानीं तदेव तत्र उक्तमस्ति प्रकृतिः स्वस्वरूपं त्यक्त्वा विकारं प्राप्नोति तदा तस्य भावः अभूततद्भावः। तर्हि कारणस्य विकाररूपेण अभूतस्य तदात्मना भावः कारणं नाम प्रकृतिः। प्रकृतेः विकाररूपेण पूर्वं विकारः नासीत् विकाररूपेण अजातः पूर्वम् इदानीं तदात्मना भावः इदानीं तादृशभावं प्राप्नोति तदेव तत्र अभूततद्भावः इति वयं वदामः। अपि च अत्र प्रकृतिविकृतेः अभेदः इत्युक्ते एकत्र एव प्रकृतिः अपि एकत्र एव अस्ति विकृतिः अपि तत्र एव अस्ति। घटः एव प्रकृतिः घटः एव विकृतिः
इति कृत्वा प्रकृतिविकृत्योः अभेदः वर्तते तदानीमेव तत्र श्रीप्रत्ययः भवति प्रकृतिविकृत्योः भेदः वर्तते इदानीम् अशुक्लत्वं घटे वर्तते परन्तु शुक्लत्वं पटे वर्तते चेत् तदानीं पटात् तत्र शुक्लात् श्रीप्रत्ययः न भवति तदर्थं तत्र उक्तमस्ति प्रकृतिविकृत्योः भेदः यथा पटं करोति इत्यत्र प्रकृतिविकृत्योः भेदः प्रकृतिः अस्ति तन्तुः विकृतिः अस्ति पटः अतः पटं करोति इति चेत् सामान्यतया अस्माकं बोधः किं भवति इति चेत् तन्तुतः पटः जायमानः अस्ति इति तादृशबोधः जायते तत्र श्रीप्रत्ययः न भवति परन्तु स्पष्टतया उक्तं यदि अपटः पटः सम्पद्यते इति वदामः चेत् तदानीं पटी भवति अथवा तादृशं रूपं भवितुमर्हति अनन्तरं यत्र प्रकृतिः न विवक्ष्यते इत्युक्ते यत्र वाक्यम् अस्ति तादृश तस्मिन् वाक्ये स्पष्टतया न ज्ञायते प्रकृतिः का इति न ज्ञायते यथा शुक्लं करोति इति वदति चेत् शुक्लं कुत्र करोति इति न जानीमः कुत्रचित् अपि भवितुमर्हति पटे भवितुमर्हति घटे भवितुमर्हति यत्र कुत्रापि भवितुमर्हति अतः यत्र प्रकृतिः स्पष्टतया न ज्ञायते तत्र तु श्रीप्रत्ययः न भवेत् इत्युक्ते स्पष्टतया अस्माकं वाक्ये बोधः भवेत् अत्र यथा उदाहरणार्थं अशुक्लं शुक्लं कृत्वा इति वयं वदामः चेत् अत्र वस्तुतः अशुक्लं घटं शुक्लं कृत्वा इति वयं वदामः चेत् स्पष्टतया ज्ञायते प्रकृतिः का इति ज्ञायते परन्तु कुत्रचित् प्रसङ्गवशात् ज्ञायते यदि अशुक्लं शुक्लं कृत्वा इति मम पुरतः घटः अस्ति अहं घटं दृष्ट्वा अहं वदामि अशुक्लं शुक्लं कृत्वा इति वदामि चेत् तत्र प्रसङ्गवशात् मया ज्ञायते प्रकृतिः का इति मया ज्ञायते तदानीं तत्र श्रीप्रत्ययः भवितुमर्हति शुक्लीकृत्य इति भवितुमर्हति परन्तु अशुक्लं शुक्लं कृत्वा इति उक्तं परन्तु कुत्र किं का प्रकृतिः इति न ज्ञायते तत्र तु श्रीप्रत्ययः न भवितुमर्हति प्रकृतिः का इति स्पष्टतया अस्माभिः ज्ञातव्या तदानीमेव श्रीप्रत्ययः भवति अस्तु इति तथा अस्ति तत्र सम्पद्य कर्ता भवेत् यस्मिन् एतादृशव्यवहारः जायते कर्ता नास्ति चेत् श्रीप्रत्ययः न भवति तत्र कर्तुः अपेक्षया अन्यकारकं वर्तते चेत् कर्ता नास्ति परन्तु अधिकरणकारकम् अथवा कर्मकारकम् अथवा यत्किमपि अन्यकारकं वर्तते चेत् तदानीमपि श्रीप्रत्ययः न भवति सम्पद्य कर्तरि एतादृशं भवेत् अस्तु अवगतं वा कोऽपि प्रश्नः अस्ति वा अन्य कोऽपि वदति वा वंशी भगिनी वदतु एकवारं किम् अवगतम् अस्तु भगिनि प्रयत्नं करिष्यामि तत्र अस्तु लघुरूपेण वदामि तत्र तु यः कर्ता विकारं प्राप्नोति सम्पद्यकर्ता इति भवति अतः तत्र सम्पद्यकर्ता कर्तुः कृ भू अस् इति एभिः धातुभिः यदा तत्र स्वीप्रत्ययविधानं भवति इति लघुरूपेण अस्ति अपि च कारणस्य विकाररूपेण न सम्पद्यकर्तुः कृभु अस्ति योगः इति न सम्पद्यकर्तरि यः विकारः जायते तादृशविकारवाची शब्दस्य कृभु अस् इत्येतेषां योगः अस्तु सम्पद्यकर्तरि यः विकारः जायते अस्तु समीकरोमि तत्र सम्पद्यकर्तरि यः विकारः भवति परन्तु तत्तु विकारः जातः तस्मात् अनन्तरम् अपि कर्ता न भवति वा तत्र भगिनि किं वदामि तत्र स एव सम्पद्यकर्ता one who has earned यः सम्पद्यते one who earned the change is the gata right and in the gata you have the vikara we have the shukla roopam that from the shukla roopam you attach the chvi pratyaya when there is a kribu as yogah अस्तु तर्हि विकारं यः प्राप्नोति कर्ता सम्पद्यकर्ता तेन सह यदि एतैः धातुभिः सह तत्र न तेन सह इत्युक्ते केन सह विकारात्मकः सम्पद्यकर्ता इति वक्तुं न शक्नुमः यः कश्चन सम्पद्यकर्ता वर्तते यस्मिन् पूर्वं यादृशभावः नास्ति इदानीं तादृशभावः जायमानः अस्ति स एव सम्पद्यकर्ता इत्युक्ते तत्र किमपि सम्पद्यते सः कर्ता किं सम्पद्यते सः कर्ता इति चेत्
भूततद्भावः इत्युक्ते विकारः पूर्वं यथा नासीत् इदानीं तादृशभावं प्राप्नोति तर्हि एतादृशसन्दर्भे सम्पद्यकर्तरी इन्दसम्पद्यकर्ता अभूततद्भावः गम्यते चेत् तदानीं तत्र विकारवाची शब्दात् कृभु अस् इत्येतैः योगे स्वीप्रत्ययः विकल्पेन भवति। अस्तु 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 अवगतं वा? अवगतं परन्तु कथं विकारवाची शब्दः तदेव खलु भगिनी शुक्ल इति अत्र विकारवाची शब्दः शुक्ल करोति शुक्लेन सह एव कृभु अस् इति धातुभिः योगे शुक्ली इति शुक्लस्य भवति तदेव खलु? आमाम् इत्युक्ते सत्यम् इत्युक्ते अत्र पश्यतु सम्पद्यकर्ता अस्ति घटः किमर्थं सम्पद्यकर्ता इत्युक्ते सः सम्पद्यते किं सम्पद्यते इति चेत् शुक्लरूपं सम्पद्यते सः इदानीं पूर्वं प्रकृतिः आसीत् अशुक्लरूपम् इदानीं शुक्लरूपं घटः प्राप्यते घटः सम्पद्यकर्ता तस्मिन् एव विकारः जायते तस्मिन् एव विकृतिः जायते शुक्लत्वं तस्मिन्नेव जायते इदानीम् अभूततद्भावः गम्यते यतोहि विकारः घटे जायते इति अस्माभिः ज्ञायते तर्हि अभूततद्भावः गम्यते अभूततद्भावः ज्ञायते एतादृशसन्दर्भे विकारवाची शब्दः कः विकारवाची शब्दः पूर्वं यथा नासीत् इदानीं तादृशभावः सः कः शुक्लरूपं तर्हि शुक्लरूपप्रातिपदिकात् शुक्लप्रातिपदिकात् स्विप्रत्ययः भवति कृभु अस् इत्येतेषां योगः तर्हि शुक्लयोगः कृभु अथवा अस् इति योगः यदा वर्तते तदानीं शुक्ल इति विकारवाची शब्दात् स्विप्रत्ययः विकल्पेन भवति। किम् अवगतं वा वंशी भगिनी? अस्तु अस्तु अतः तत्र अशुक्लं शुक्लं करोति तत्र तु अशुक्लम् इति सम्पद्यकर्तरी भवति शुक्लं करोति न न न न अशुक्लं सम्पद्यकर्तरी नास्ति सम्पद्यकर्ता तु घटः एव। ओके अस्तु तर्हि अशुक्लम् इति किं वदामि विकारवाची शब्दः तु शुक्लः अस्ति न अशुक्लम् अशुक्लतः शुक्लरूपमेव अभूततद्भावः अशुक्लतः तु शुक्ल इत्युक्ते अहं यदा वाक्यं वदामि अशुक्लं घटं शुक्लं कृत्वा अथवा अशुक्लः घटः शुक्लः भवति इति यदा अहं वदामि तदानीम् अहम् भावं कथं जानामि इति चेत् केवलं शुक्लं करोति इति शुक्लम् इति एव वदति चेत् तदानीम् अहम् अभूततद्भावं न जानामि अशुक्लम् इति वदनेन पूर्वम् अशुक्लरूपेण आसीत् इदानीं अशुक्लरूपं प्राप्नोति इति अभूततद्भावः गम्यते तस्मिन् वाक्ये। अस्तु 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 यावत्पर्यन्तम् अशुक्लम् इति न वदामः तावत्पर्यन्तम् अभूततद्भावः अस्ति इति न ज्ञायते। अस्तु अस्तु भगिनि अवगतवती परन्तु प्रतिपादने तत्र क्लेशः अस्ति तत्र अस्तु घटः एव तत्र प्रकृतिः अस्ति परन्तु सम्पद्यकर्तरी यदा विकारवाची विकारं प्राप्नोति तेन सह एव तत्र घटः एव किम् अस्ति प्रकृतिः अस्ति घटः एव सम्पद्यकर्ता अपि अस्ति यदा अभूततद्भावः घटे अस्ति तस्मात् विकारः जायते घटस्य विकारः जायते ते विकारवाची शब्देन सह कृभु अस् एभिः धातुभिः तत्र च्वी प्रत्ययस्य विधानं भवति एवं सम्यक् वा भगिनि श्रूयते वा? धातुतः च्वी प्रत्ययः न भवति परन्तु विकारवाची शब्दात् च्वी प्रत्ययः भवति यदा कृभ्वस्ति योगः वर्तते। कृभु अस् इति धातुभ्यः च्वी प्रत्ययः न भवति सामान्यतया धातुभ्यः च्वी प्रत्ययः भवति खलु अयं तु तद्धितप्रत्ययः अतः प्रातिपदिकात् भवति न तु धातुभ्यः। अस्तु सत्यम् अतः तत्र
अशुक्लस्य तत्र अशुक्लः यदि शुक्लः अत्र विकारवाची शब्दः अस्ति तेन सह तत्र च्वी प्रत्ययान्तः शब्दः विधीयते यथा कृ भू अस् एभिः धातुभिः योगः अस्ति इति सम्यक् वा वक्तव्यं यत् आमामां विकारवाची शब्दात् ची प्रत्ययः विधीयते ची प्रत्ययान्तशब्दः विधीयते न ची प्रत्ययः विधीयते कृब् अस्ति योगे अस्तु अस्तु अवगतं तत्र सम्पद्यकर्ति इत्यस्य एव ईषद् क्लेशः आसीत् अधुना तु स्पष्टमस्ति सम्पद्यकर्तरि तत्र कश्चन नूतनभावः ज्ञायते यदा ज्ञायते विकारवाची शब्दात् ची प्रत्ययः अस्तु तत्र कस्यचित् क्लेशः अस्ति वा अत्र अस्मिन् सूत्रे कश्चन क्लेशः वर्तते अहं शुक्लं घटं शुक्लीकरोमि एवं वक्तुं शक्यते वा भगिनि अहं शुक्लं घटं शुक्लीकरोमि इति वदति चेत् तत्र स्पष्टता नास्ति अहम् अशुक्लं घटं हा सम्यक् अशुक्लं घटं शुक्लीकरोमि सम्यक् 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 अस्ति केवलं तत्र समासः न भवति शुक्लीकरोमि इत्यत्र समासः नास्ति अस्तु अस्तु किञ्चित् अग्रे गच्छामः अत्र सम्पद्यकर्तरि इति एव उक्तमस्ति कर्तुः एव प्राधान्यं तत्र सम्पद्य अधिकरणं किमपि अस्ति चेत् तत्र न भवति इति प्रतिपादनार्थम् अत्र एकम् उदाहरणम् अस्ति तत्र किं श्रीराम महोदय पठति वा क्षम्यतां भगिनी अनन्तरं पठामि ओ अस्तु अस्तु नास्ति चिन्ता तर्हि अत्र कः अस्ति तत्र उषा भगिनी पठतु भगिनि कुत्र भवत्याः स्क्रीन् मध्ये अस्ति वा भगिनि मम स्क्रीन् मध्ये अभूततद्भावे अस्तु अस्तु क्षम्यताम् ओके अदेव गृहे अदेवगृहे देवगृहे सम्पद्यते इत्यादिषु च्वी इति प्रत्ययः न विधीयते यतोहि अत्र देवगृहं सम्पद्यकर्ता नास्ति किन्तु अधिकरणसम्बन्धेन भवति यथा परिवर्तनं कर्तृकृतं भवति तदा च्वी प्रत्ययः विधीयते उदाहरणं मृतं घटीं करोति घटीकरोति यदा परिवर्तनं केवलम् अधिकरणसम्बन्धेन भवति तदा च्वी प्रत्ययः न भवति उदाहरणम् अदेवगृहे देवगृहे सम्पद्यते देवगृहं सम्पद्यते वा देवगृहे सम्पद्यते पूर्वं गृहं देवगृहं न आसीत् पश्चात् देवता आराधनया देवतायाः प्रतिष्ठा पूजनादिभिः कारणैः देवगृहत्वं प्राप्तम् अत्र अभूततद्भावः अधिकरणसम्बन्धेन जातः न तु कर्तृकृतः यदा गृहे देवतायाः मूर्तिः स्थाप्यते तत्र पूजनम् आराधनं च क्रियते तदा तत् गृहं देवगृहं भवति एवं परिवर्तनं कर्तृकृतं न कर्तृकृतं न किन्तु अधिकरणसम्बन्धेन भवति अस्तु अदेव गृहे वयं पूर्वं दृष्टवन्तः अशुक्लं घटं शुक्लं कृत्वा इत्यस्य कृते अत्र च्वी प्रत्ययः भवति इदानीं प्रत्युदाहरणम् अस्ति अधिकरणम् अस्ति चेत् अधिकरण सम्बन्धः अस्ति चेत् तत्र च्वी प्रत्ययः न भवति इति अदेवगृहम् इदानीं देवगृहं भवति इत्यस्य कृते अदेवगृहे देवगृहे सम्पद्यते इत्यादिषु सम्पद्यकर्ता यद्यपि देवगृहम् अस्ति सम्पद्यकर्ता अत्र विकारं न प्राप्यते अधिकरणम् एव अत्र अदेवगृहम् इदानीं देवगृहत्वं प्राप्यते इत्यस्य कृते च्वी प्रत्ययः न विधीयते
परन्तु मृतं घटीं करोति, घटीकरोति। पूर्वं घटं न आसीत्, मृदमेव अस्ति। मृदात् अहं घटं करोमि चेत् अहं वक्तुं शक्नोमि घटीकरोमि, घटीकरोमि इत्यस्य कृते च्वी प्रत्ययः अस्ति। पूर्वं मृतमेव अस्ति, इदानीं घटं जायते इत्यस्य कृते च्वी प्रत्ययः भवति। परन्तु अदेवगृहे देवगृहे सम्पद्यते इत्यस्य कृते अधिकरणमेव पूजना आराधने पूजा अपि च आराधनाः आराधनायाः कारणेन देवगृहत्वं यद्यपि प्राप्नोति तत्र च्वी प्रत्ययेन न वक्तुं शक्नुमः इति अत्र दत्तम्। देवतायाः मूर्तिः स्थाप्यते, तत्र पूजनम् आराधनं क्रियते, परन्तु च्वी प्रत्ययेन न वक्तुं शक्नुमः। अत्र इत्युक्ते अत्र प्रकृतिः का, कुत्र विकृतिः जायते? प्रकृतिः देवगृहम् एव, ऐ मीन् अदेवगृहं, देवगृहम् इति प्राप्तं। देवगृहम् इति इदानीं यद्यपि अस्ति तत्र अधिकरणमेव भवति। घटम् इत्यस्य कृते मृदं घटीकरोति इत्यस्य कृते मृत्तिका पूर्वं घटं न आसीत्, परन्तु मृदमेव इदानीं घटं जायते, तत्रापि अधिकरणमेव। मृदं घटीकरोति इत्यस्य कृते मृतं घटीं करोति इत्यस्य कृते घटीकरोति च्वी प्रत्ययः दृश्यते। अदेव गृहम् इदानीं देवगृहत्वं जायते, तत्र अधिकरणसम्बन्धेन भवति। देन् सम्पद्यकर्ता इति नास्ति इति। सम्पद्यकर्ता इति चेत् सम्पद्यकर्ता देर् वास् अ स्टेट्मेण्ट् हियर्, यदा परिवर्तनं केवलम् अधिकरणसम्बन्धेन भवति, पि प्रत्ययः न भवति। पूर्वं गृहं देवगृहं न आसीत्, पश्चात् देवता आराधनया देवतायाः प्रतिष्ठा पूजनादिभिः कारणैः देवगृहत्वं प्राप्तम्। अत्र अभूततद्भावः अधिकरणसम्बन्धेन जातः, न तु कर्तृकृतः, न तु कर्तृकृतः। कर्तृकृतः अत्रापि इदन्न किं वक्तव्यं, न तु कर्तृकृतः। अत्र देवगृहं सम्पद्यकर्ता नास्ति खलु? सम्पद्यकर्ता अस्ति वा? सम्पद्यकर्ता नास्ति, अधिकरणमेव। सम्पद्यकर्ता तत्र अदेवगृहे देवगृहत्वं कथं प्राप्तम्? देवगृहत्वं कथं प्राप्तं? पूर्वं प्रकृतिः एव पूर्वं सम्पद्यकर्ता इति, सम्पद्यतेः कर्ता सम्पद्यकर्ता सम्पद्यति। इदानीं देवगृहत्वमपि सम्पादनम् अस्ति, परन्तु तद् सम्पद्यकर्ता इति न वक्तुं शक्नुमः। No, it has an association. It has an association with the deity. अतः एव तत्र देवगृहत्वं प्राप्नोति। इत्युक्ते तत्र गृहे एव साक्षात् किमपि कृतम् इति नास्ति खलु? तत्र गृहे गृहस्य अन्ते पूर्वमेव अस्ति इति वा भगिनि? गृहत्वं पूर्वमेव अस्ति। अस्तु अस्तु। देवत्वं साक्षात् देवत्वं साक्षात् गृहे न प्राप्तं। गृहे कथं प्राप्तम् इति चेत् तत्र असोसियेशन्, ड्यू टु द असोसियेशन् वित् द विग्रह। अस्तु, न तु डायरेक्ट्लि नास्ति कर्ता इट्सेल्फ्। तत्र देवगृहं तु सम्पद्यकर्ता नास्ति, तत्र
देवतायाः मूर्तेः च आराधनम् एतत् सर्वं यदा क्रियते तदानीं तत्र गृहं देवगृहम् इति स्थानं प्राप्नोति। परन्तु अभूत तद्भावः नास्ति, इत्युक्ते तत्र देवतायाः या मूर्तिः अस्ति, इदानीं मूर्तिः अस्ति, मूर्तौ तत्र दैवत्वं नास्ति, पूर्वं नास्ति। यदा पूजादिकं सर्वं क्रियते तदानीं तत्र दैवत्वम् आयाति। तर्हि अत्र मूर्तिः एव सम्पद्यकर्ता इति वक्तुं शक्नुमः। मूर्तिः पूर्वं तत्र दैवत्वं नासीत्, इदानीं तत्र दैवत्वं प्राप्तं। तादृशमूर्तेः अधिकरणमस्ति गृहम् खलु। देवता कृते च्वी प्रत्ययेन वक्तुं शक्नुमः वा? इदानीम् एकक्षणं देवतायाः विषये इदानीं त्यजतु। अत्र अस्माकं पुरतः वाक्यं किम् अस्ति? अदेव गृहे देवगृहे इति अस्ति। यदि अस्माकं पुरतः वाक्यं यथा भवती वदति अदेवता देवतां प्राप्नोति, देवतां सम्पद्यते, अदेव विग्रहः दैवत्वं प्राप्नोति इति तथा किमपि वदति चेत् तद् भिन्नवार्ता। परन्तु अत्र अस्माकं पुरतः एकक्षणम्, अस्माकं पुरतः अदेव गृहे देवगृहे सम्पद्यते इति एव वाक्यं, तत् सम्यक्तया ज्ञातव्यम्। आं भगिनि, अदेव गृहे देवगृहे सम्पद्यते इत्यस्य कृते अधिकरणसम्बन्धेन भवति, न तु सम्पद्यकर्ता सम्बन्धेन नास्ति इति। अस्तु अस्तु, अवगतं वा? आं भगिनि, दैवत्वं देवतारूपेण एव वयं वक्तुं शक्नुमः। अस्तु अस्तु भगिनि। तत्र सामान्यगृहम् अस्ति, तादृशगृहम् इदानीं दैवत्वं देवगृहम् इति स्थानं कथं प्राप्नोति इति चेत् तस्मिन् गृहे देवतायाः आराधनं यत् सर्वं वयं कुर्मः, तदानीं तत्र कोऽपि वदति ओ इदं मन्दिरं वर्तते इति वदति। इदानीं सामान्यगृहम् अस्ति, अमेरिकादेशे तु बहुधा दृश्यते खलु, सामान्यगृहम् अस्ति, तत्र प्रथमतया मूर्तेः स्थापनं सर्वं भवति। पूर्वं सामान्यगृहम् इदानीं दैवगृहं जातं, यतोहि तत्र मूर्तिः सर्वम् अस्ति, मूर्तेः आराधना सर्वं भवति तत्र इति कृत्वा दैवगृहम् इति जातं। परन्तु तत्र अभूततद्भावः गृहे अस्ति वा इति चेत् गृहे अभूततद्भावः अस्ति, परन्तु अधिकरणसम्बन्धेन अस्ति, सम्पद्यकर्ता इति न वक्तुं शक्नुमः। अस्तु, इति एव तत्र वार्ता भगिनी। तत्र कर्तृकृतं भवति यदा तत्र कर्तुः अपेक्षितः अस्ति वा? यदा परिवर्तनं कर्तृकृतं, यदि अहं घटं बहिः स्थापयामि, वर्षात् अनन्तरं शुक्लः घटः भवेत् पूर्वं, तस्मात् अशुक्लः भवेत्, तत्र कर्तुः नास्ति किल? तत्र कर्तरि एव तत्र तादृशं रूपं जायमानम् अस्ति खलु। शुक्लः अशुक्लः भवति, अशुक्ली भवति इति चेत् इदानीं घटे एव शुक्लरूपम् अस्ति, तादृश अशुक्लरूपम् इदानीम् अशुक्लरूपेण परिवर्त्यते, तदपि अभूततद्भावः। अस्तु अस्तु, कर्तृकृतम् इत्युक्ते तत्र प्रकृतौ एव भवति इति विवक्षितं वा? कर्तृकृतम् इत्युक्ते कर्तृकृतम् इत्युक्ते कर्तरि एव जायमानम् अस्ति इति अर्थः। परिवर्तनं कर्तृकृतम् इत्युक्ते कर्तरि जायमानम् अस्ति इति। अस्तु अस्तु अस्तु, अवगतम्। अथवा कर्तृकृतम् इत्यस्य अपेक्षया परिवर्तनं कर्तरि भवति इति अहं लिखामि, तदानीं तत्र ईषत् क्लेशः अस्ति, कर्तुः कृतम् इति। अस्तु, सन्देहः अस्ति। अत्र प्रायः गृहस्य विषये आरोपणमेव भवति खलु, तत्र पूजादिकं मुहूर्तवतो भवति। तदनन्तरं गृहं यथा पूर्वम् अस्ति तदेव अस्ति, किमपि गृहं तु आरोपे इदानीं देवगृहम् अस्ति इदं गृहम् इति वदामः। अत्र साक्षात् प्रवृत्ति इत्युक्ते विकारः कोऽपि न दृश्यते, अनुभूयते, विकारः न दृश्यते, परन्तु तद् एतादृशप्रयोगः अस्ति, अदेव गृहं देवगृहं जातम् इति प्रयोगः अस्ति खलु। इदानीं तत्र मम सन्देहमस्ति, उदाहरणम् अदेव गृहे देवगृहे सम्पद्यते इति अस्ति, सम्पद्यते इति क्रियापदं, तर्हि तत्र कर्तृपदं किम्? जनः देवगृहे
देवगृहे देवगृहे सम्पद्यते इति भवति वा? यतोहि मम सन्देहः अस्ति तत्र कथं वाक्यं भवति इति। अदेवगृहे देवगृहे केन सम्पद्यते? केनचित् पुरुषेण सम्पद्यते, केनचित् मनुष्येण देवगृहे तत्र आचार्येण कर्त्रार्थे अस्ति इति वदति चेत् अर्चकः अदेव गृहे देवगृहं सम्पद्यते इति वदतु। अर्चकः अथवा पूजारी देवगृहं सम्पद्यते इति चेत् अर्चकः अदेवगृहं देवगृहं सम्पद्यते इति वदामः चेत् इदानीं देवगृहम् अधिकरणं नास्ति इति वदामः वा? न, तदानीमपि तत्र कश्चन क्लेशः अस्ति। अदेवगृहं देवगृहं जातम् इति वयं वदामः चेत् यथा भवान् वदति गृहे तत्र साक्षात् परिवर्तनं नास्ति खलु? परिवर्तनं नास्ति। अत्र प्रयोगे सप्तमी अस्ति इति कृत्वा तत्र अधिकरणत्वम् इति नास्ति। सप्तमी अस्ति इति कृत्वा अधिकरणत्वं स्पष्टतया ज्ञायते। अन्यरूपेण वदति चेदपि साक्षात् गृहं तत्र कर्ता इति नास्ति, सम्पद्यकर्ता नास्ति गृहम्। अत्र कर्मपदम् अस्ति, कर्मपदरूपेण प्रयुक्तं भवतः वाक्ये, परन्तु तत्र सम्पद्यकर्ता इति वक्तुं न शक्नुमः। तस्मिन्नेव विकारः जायते इति नास्ति खलु? अतः सम्पद्यकर्ता नास्ति। अत्र एवं रीत्या वाक्यं दत्तं येन अधिकरणम् अस्ति इति स्पष्टतया ज्ञातुं शक्यते इति कृत्वा अदेव गृहे इति उक्तं। परन्तु भवतः वाक्ये कर्मपदरूपेण वदति चेदपि तत्रापि सम्पद्यकर्ता नास्ति इत्येव वक्तव्यम् खलु? विकारः तत्र न जायते, कर्तरि विकारः जायेत। अस्तु भगिनि, मम सन्देहः इदानीं द्वितीयसन्देहः अस्ति। इदानीं विकारः, इदानीं प्रथमविकारः अस्माभिः दृष्टं शुक्लं शुक्ली भवति, तत्र गुणस्य विकारः अस्ति। गुणः इदानीं नास्ति, इदानीं गुणवान् अस्ति। इदानीं द्वितीय उदाहरणं मृतं घटी करोति इति अस्ति। घटी भवति, घटौ घटी करोति। तदपि अहं त्यक्तवती। इदानीं तादृश उदाहरणं मास्तु। अघटं घटं करोति इति स्थापितवती, तदानीं स्पष्टता भवति। अघटं घटं करोति, अघटं घटं करोति इति अस्ति। तत्र द्रव्यं साक्षात् द्रव्यस्य एव परिवर्तनम् अस्ति। पूर्वम् अघटम् आसीत्, इदानीं घटं करोति। पूर्वं मृत्तिकारूपेण आसीत् इत्येव अघटम्। इदानीं द्वितीयविकारः इति वक्तुं शक्नुमः वा? यतोहि तत्र न श्रुतं, विकारः मध्ये न श्रुतं, पुनः वदतु। इदानीं तु द्वितीयविधविकारः इति वक्तुं शक्नुमः वा? पूर्वं शुक्लं भवति इत्यत्र गुणस्य विकारः, इदानीं द्रव्यस्य विकारः, एवं क्रियायाः विकारः अपि भवितुम् अर्हति वा इति सन्देहः। कन्दुकः अस्ति, इदानीं क्रिया नास्ति कन्दुके, इदानीं कन्दुकः गच्छति, तर्हि तत्र विकारः इति परिगण्यते वा, नो चेत् विकारः नास्ति? विकाराणां भेदः कति विधः इति मम सन्देहः अस्ति। कुत्र कुत्र भवितुमर्हति? यत्र कुत्रापि एतादृश निमित्तानि पूरितानि तत्र भवितुमर्हति। यथा भवान् वक्तुम् इच्छति अगतः घटः गतः इति वा? इदानीं तं सम्पद्यते गतः इति एवं अगतं यानं गतं, तर्हि गति भवति इति वा? एतादृशप्रयोगः तत्र कुत्रचित् शास्त्रे दृश्यते वा इति द्रष्टव्यम्। अत्र विकारः अस्ति इति परिगण्यते वा न वा इति मम सन्देहः अस्ति। तत्र विकारः कतिविधः भवितुम् अर्हति इत्यपि सन्देहः अस्ति। इत्युक्ते कोशे पश्यति चेत् गति इति रूपमेव नास्ति, अतः प्रायः गुणस्य द्रव्यस्य एव भवेत् इति चिन्तयामि। इत्युक्ते तत्र क्रियायाः तादृश उदाहरणं
भगिनी तत्र अष्टाध्यायीम् एकम् उदाहरणं दत्तमस्ति अदूरं दूरं करोति सम्पद्यते दूरम् इति क्रिया नास्ति खलु दूरं क्रिया नास्ति दूरं क्रिया नास्ति कस्मिन् अर्थे तर्हि कस्मिन् अर्थे वदामः दूरम् इति दूरम् इति गुणः वा धर्मः दूरमिति तु तत्र गुणः इति वक्तुं शक्नुमः यतोहि किं संख्या परिमाण पृथक्त्व परत्व परत्व अपरत्वं परत्वं प्रायः अपरत्वं परत्वम् इति एव अस्ति समीपं दूरम् अस्तु अस्तु गुणः एव भवति अस्तु अस्तु अतः तत्र क्रियायाः उदाहरणं मया न दृष्टम् एतावता तर्हि द्रव्ये भवति गुणे भवति इति वक्तुं शक्नुमः क्रियायाः उदाहरणम् उदाहरणं नास्ति तु मम अस्ति विकारः न वा इति सन्देहः विकारः इति भाति तत्र गतः अगतः इति विकारः एव खलु इत्युक्ते विकारः इत्युक्ते घटः गतः अगतः इत्यत्र घटे विकारः जायते वा नास्ति खलु अत्र विकारः तदपि अधिकरूपेण अस्ति खलु विकारः न दृश्यते गमनम् अस्ति न पुनः वदतु श्रीराममहोदय न श्रुतं मध्ये गृहे यथा विकारः न दृश्यते तद्वत् यानि विकारः नास्ति विकारः न दृश्यते अभूततद्भावः गम्यते वा न वा इति प्रश्नः तर्हि घटे अभूततद्भावः न गम्यते इदानीं पायिण्ट् ए अस्ति पायिण्ट् ए तः पायिण्ट् बि तः पायिण्ट् बि पर्यन्तं घटः प्राप्तः तर्हि यदा पायिण्ट् बि प्राप्तं तदानीं घटे पूर्वं यादृशरूपम् आसीत् तादृशरूपमेव इदानीमपि अस्ति खलु अतः कथम् अभूततद्भावः इति वक्तुं शक्यते अस्तु भगिनि धन्यवादः अस्तु अस्तु तत्र विजयलक्ष्मी भगिनी किमपि उक्तवती वा तदेव मार्गे गच्छति तदपि अधिकरणरूपेण एव वक्तुं शक्यते खलु मार्गे आम् आम् अधिकरणरूपेण इत्युक्ते याने क्रिया जायते परन्तु क्रियया परिवर्तनं जायते इति नास्ति इदानीं तत्र चक्रे मृत्तिका वर्तते इदानीं चक्रभ्रमणं यदा जायते तदानीं तत्र मृत्तिकायाः अपि परिवर्तनं जायते तदानीं घटः जायते तत्र क्रियया परिवर्तनं जायते इति दृश्यते खलु यदा घटस्य परन्तु तत्र वयं किं वदामः अकुम्भं कुम्भं करोति इत्येव वदामः क्रिया अपि तत्र अन्तर्भूतः अस्ति तया क्रियया परिवर्तनं जायते परन्तु तत् सर्वं स्वीकृत्य द्रव्ये एव वयं वदामः अकुम्भं कुम्भं करोति इति कुम्भीकरोति कुम्भीकरोति भवति वा भगिनि आमाम् कुम्भीकरोति इत्युक्ते कुम्भस्य निर्माणं करोति इति कुम्भस्य निर्माणं करोति इति एव घटस्य निर्माणं करोति इति एव कुम्भीकरोति इत्युक्ते घटस्य निर्माणं करोति इति एव महोदय किमस्ति अस्तु इदानीम् उदाहरणानि अकारान्तानि सन्ति घटं अनन्तरं घटम् इति तु यदा हलन्तम् अस्ति तर्हि ची प्रत्ययं केवलं योजयामः वा पर्याप्तं भवति वा लघु इत्यस्य लघ्वी इति भवति उकारान्त अस्ति खलु उकारान्तः भवति इत्युक्ते कुत्रचित् तत्र सूत्रद्वयं वर्तते तद् वयं पश्यामः अस्य च्वौ इति एकं सूत्रमस्ति अनन्तरम् अन्यदपि सूत्रं वर्तते तत्र सूत्रद्वयम् अस्ति तत्र अस्य च्वौ अच्वौ च इति सूत्रद्वयं वर्तते तर्हि अस्य च्वौ इत्यनेन किं भवति इति चेत् एकक्षणं न अत्र त्वौ च इति सूत्रेण किं भवति इति चेत् च्वी प्रत्यये परतः अजन्तस्य अङ्गस्य दीर्घः भवति
अजन्तम् अङ्गमस्ति चेत् दीर्घः भवति चौ प्रत्ययपरे। इदानीम् अस्य चौ इत्यनेन अवर्णान्तस्य अङ्गस्य चौ परतः ईकारादेशः भवति। तर्हि इदं सूत्रं वस्तुतः चौ च इत्यस्य अपवादरूपेण अस्ति। अवर्णन्तः अपि अजन्तमङ्गम्, अजन्तमङ्गस्य दीर्घ इकारादेशः अवर्णस्य दीर्घ इकारादेशः भवति। तर्हि कटु अलघुः अथवा अलघुः लघुः भवति इति वदामः चेत् तत्र लघु इत्यत्र ऊकारस्य स्थाने न तत्र तु अजन्तमङ्गमस्ति खलु, अजन्तमङ्गस्य तत्र दीर्घादेशः भवति। न चौच एकक्षणं चौच इति सूत्रेण अजन्त अङ्गस्य दीर्घः भवति। तर्हि पटु इति अस्ति चेत् पटु करोति इति भवति, पटु भवति। भगिनी अत्र यस्यचित् कार्यं कर्तुं शक्नोति वा? तद्धितं वा प्रत्ययः तद्धितप्रत्ययः एव, परन्तु यस्येति च इत्यस्य अपेक्षया अत्र विशिष्टसूत्राणि सन्ति खलु, अस्य चौच इति, अतः तदेव प्रथमं कार्यं करोति। केवलम् अजन्तम् अङ्गमस्ति चेत् अजन्तम् अङ्गमस्ति चेत् अजन्तम् अस्ति। अस्तु, अस्य चौ च अस्तु। ओके, किमपि वदति वा केनपि? ओके, अग्रे गच्छामः वा? आं भगिनि, क्षम्यतां। भवान् पठितुम् इच्छति वा? किञ्चित् पठतु, एकं परिच्छेदं स्वीकरोतु तस्य प्रसङ्गे। आं पठामि। व्यस्तः अस्ति चेत् अन्य कोऽपि व्यस्तः अस्ति वा? आं भगिनि, व्यस्तः अस्मि। अस्तु, तर्हि नास्ति चिन्ता, तत्र शुभदा भगिनी पठतु। सापि वक्तुं न शक्नोति इति वदतु भगिनि। ओ, इत्युक्ते शुभदा भगिनी अपि वक्तुं न शक्नोति वा? सन्देशं प्रेषितवती तत्र समस्या। ओके ओके ओके, तर्हि तत्र भवती एव पठतु। अस्तु भगिनि, अस्तु। देवगृहस्य देवताराधनत्वेन अभूतस्य प्रागुत्तरकालं देवतादेयसम्बन्धेन तदात्मकत्वं किमस्ति? तदात्मकत्वम् आपद्यमानस्य भवति अयम् अभूततद्भावः। सः तु अधिकरणस्य न कर्तुः। The Devagruham temple is not at a place of worship, but due to future association with deity, it acquires that nature. This is Abhuta Tadbhavaha of the location, Adhikaranam, not of the agent Karta. Astu, पूर्वस्मिन् उदाहरणे अदेवगृहे देवगृहे सम्पद्यते इत्यस्मिन् उदाहरणे तत्र देवगृहस्य देवगृहं पूर्वम् अदेवगृहम् आसीत्, अधुना देवगृहं जातः इति अर्थः बुध्यते। अभूतस्य प्राक् उत्तरकालं देवतादेयसम्बन्धेन। अस्तु, तत्र तु प्राक् तु देवगृहं नास्ति, तस्मात् देवतादेयसम्बन्धेन तदात्मकत्वम् आपद्यमानस्य भवति। अस्तु, देवता मूर्ति यथा चिन्तयतु, तत्र देवगृहमस्ति, तस्मिन् तत्र देवतामूर्ति स्थापयामः, तस्मात् देवगृहं भवति। अथवा देवतादेयसम्बन्धेन तदात्मकत्वम् आपद्यमानस्य इत्युक्ते तदेव तत्र देवतामूर्तेः स्थापना तत्र देवगृहं भवति इति अभूततद्भावः प्रतीयते।
परन्तु तत्र देवगृहे इति यत् अदेवगृहे इति उक्तं तत्र तु प्रकृतिः नास्ति, परन्तु अधिकरणवाची शब्दः अस्ति इति कारणात् तत्र च्वी प्रत्ययविधानं न भवति, यतोहि तत्र प्रकृतेः विवक्षा नास्ति परन्तु अधिकरणस्य विवक्षा अस्ति। यतोहि अभूततद्भावः तु भवति एव, परन्तु च्वी प्रत्ययविधानं न भवति इति अस्मिन् उदाहरणे उक्तः अस्ति भगिनि। यतोहि कर्तुः तत्र विकारः शब्दः न जातः, परन्तु अधिकरणवाची शब्देषु तत्र विकारः जातः इति अवगच्छति। समीचीनं। अधिकरणवाची शब्दे विकारः अस्ति इति दृश्यते, वस्तुतः विकारः नास्ति। अधिकरणवाची शब्दे विकारः नास्ति, अस्ति इति भाति, परन्तु वस्तुतः नास्ति। विकारः तु गृहे नास्ति, विकारः तु तत्र मूर्तौ एव अस्ति। देवगृहस्य परन्तु मूर्ति तु तत्र स्थापयित्वा मूर्तेः विकारः कथं भवति? गृहस्य मूर्तिः सामान्यमूर्तिः आसीत् पूर्वं, सामान्यमूर्तिः आसीत् पूर्वं, तर्हि पूजाराधनम् इत्यादिकं कृत्वा दैवत्वं प्राप्तं मूर्तिः। अस्तु, समीचीनं। तर्हि तादृशमूर्तेः सह सम्बन्धः वर्तते गृहस्य इति कृत्वा गृहस्य अपि दैवत्वम् इति अध्यारोपितं, देवगृहम्। अस्तु अस्तु, अवगतम्। तर्हि विकारः तु गृहे नास्ति, अभूतभावः गृहे अस्ति इति भाति। अदेवगृहे देवगृहे सम्पद्यते इति, परन्तु तथा नास्ति इति अर्थः। अस्तु, तर्हि धन्यवादः भगिनी। इदानीम् अग्रे गच्छामः। किं तत्र अरुणा भगिनी पठति वा? आं भगिनि। अयं च्वी इति प्रत्ययः तद्धितप्रत्ययः वर्तते। यथा अशुक्लं शुक्लं कृत्वा इति शुक्लीकृत्वा। यत् शुक्लं नास्ति इदानीं शुक्लं जातम्। एकनिमिषं। जातम्, ऐ एम् नाट् एबल् टु से द अदर् वर्ड्। मूलरूपेण घटः मूलरूपेण मृत्तिकायाः वर्णे अस्ति, अर्थात् घटः शुक्लवर्णे नास्ति। घटस्य प्रकृतिः शुक्लवर्णीय नास्ति। इदानीं केनचित् कारणेन घटः शुक्लवर्णीयः जातः, अतः अशुक्लवर्णः घटस्य प्रकृतिः आसीत्। इदानीं तस्य घटस्य विकारः शुक्लवर्णः वर्णे जातः। अशुक्लः घटः शुक्लः सम्पद्यते इति। एतादृशविकारस्य निर्देशः यत्र क्रियते तत्र प्रकृतसूत्रस्य प्रयोगः क्रियते। अस्य उल्लेखार्थं सूत्रे अभूत तदभावः इति शब्दस्य प्रयोगः कृतः पाणिनिना। शुक्लवर्णस्य भावः घटे सम्पद्यते इति आशयः। अशुक्लः घटः शुक्लः सम्पद्यते इति। कर्तरि घटे यः विकारः शुक्लः सम्पद्यते, तस्मात् विकारवाची शब्दात् च्वी इति प्रत्ययः भवति। अत्र सम्पद्यते इत्यस्य कर्ता अस्ति घटः। घटः एव विकारं सम्पद्यते। घटः शुक्लः सम्पद्यते। विकारवाचिना शुक्लः इति शब्दात् प्रकृतसूत्रेण प्रत्ययः विधीयते। एतत् दर्शयितुम् अस्मिन् सूत्रे सम्पाद्यकर्तरि इति शब्दस्य प्रयोगः कृतः। कर्तरि घटे यः विकारः शुक्लः सम्पद्यते, तस्मात् विकारवाचिशब्दात् च्वी प्रत्ययः विधीयते। अधुना अत्र च्वी प्रत्ययविषयं किमर्थं प्रयुज्यमिति उक्तं। च्वी प्रत्यय तद्धितप्रत्ययः।
तदर्थम् अशुक्लं शुक्लं कृत्वा इति शुक्लीकृत्वा शुक्लीकृत्वा इति श्रीशब्द इति अहं मन्ये यत्र अर्थमस्ति अशुक्लं शुक्लं कृत्वा इति शुक्लीकृत्य अत्र गतः अस्ति यत्र शुक्लं नास्ति भजन इदानीं शुक्लं जातः अतः शुक्लं शुक्लं कृत्वा इति दत्तं घटः एव अत्र उदाहरणमस्ति घटः मूलरूपेण शुक्लवर्णः नास्ति मृत्तिकावर्णः एव अस्ति ततः घटः शुक्लीवर्णे नास्ति कृत्वा घटस्य वयं जानीमः प्रकृति विकारं भवति तदेव तत्समये क्षीपत्ये उच्यते अतः घटस्य प्रकृतिः शुक्लवर्णः नास्ति पूर्वम् इदानीं केनचित् कारणेन घटः शुक्लं भवति शुक्लवर्णीय जातः भवति अतः शुक्लवर्ण घटस्य प्रकृति आसीत् वयं पठितवन्तः पूर्वसूत्रे प्रकृति अत्र विकार अत्र भवति तदेव अभाव अभूत तद्भावः इति वयं पठितवन्तः अतः घटः पूर्वं मूल मृत्तिकारूपम् अस्ति अधुना शुक्लं भवति न घटः मृत्तिकारूपम् अस्ति इति मृत्तिकारूपम् इत्युक्ते आम् इत्युक्ते अशुक्लरूपम् आसीत् अशुक्लरूपम् अस्ति अधुना इदं सूत्रे चतुर्दशस्य प्रयोगः शुक्लवर्णस्य भावः घटे सम्पद्यते इति आशयः अशुक्लः कुत्र अशुक्लः किम् इति अस्ति प्रश्नः अस्ति चेत् अशुक्लः घटः शुक्लः अशुक्लघटः शुक्लं सम्पद्यते इति अर्थं कर्तरि घटे अस्ति विकारः शुक्लः घट कर्तरि विकारः शुक्लः सम्पद्यते तस्मात् विकारवाचशब्दात् च्वि इति प्रत्ययः भवति अतः शुक्लशब्दात् च्वि प्रत्ययः विधीयते विकारवाची शब्दात् शुक्लात् इति वदामः चेत् स्पष्टता भवति शुक्लात् भवति विकारवाची शब्दात् शुक्लात् च्वि प्रत्ययः विधीयते विकल्पेन अत्र सम्पद्यते इत्यस्य कर्ता अस्ति घटः घटः एव विकारं सम्पद्यते अस्तमस्ति विकारवाचिनः शुक्ल इति शब्दात् प्रकृतसूत्रेण प्रत्ययः च्वि प्रत्ययः विधीयते विकल्पेन सूत्रे अतः विकारवाचिन एतद् दर्शयितुं शुक्लं विकारवाचिन च्वि प्रत्ययः विधीयते इति उदाहरणार्थं वाक्ये अस्ति अस्मिन् सूत्रे सम्पद्य कर्तरि इति शब्दप्रयोगः कृतः सारांशः कर्तरि इति घटे कर्ता अत्र विकारः भवति शुक्लमस्ति पूर्वम् अधुना शुक्लं सम्पद्यते तस्मात् शुक्लम् इति शुक्लतया च्वि प्रत्ययः विधीयते विकल्पेन समीचीनं भगिनि सम्यक् धन्यवादः अस्तु तर्हि किञ्चित् उदाहरणम् एकवारं शोभा भगिनी पठति वा उदाहरणम् आं भगिनि तत्र अशुक्लं शुक्लं कृत्वा इति शुक्लीकृत्य शुक्ला योगः अम् योगः च्वी योगः कृ योगः त्वा प्रत्ययः च्वी इति प्रत्यये चकारस्य चुटु इति इत्संज्ञा तस्य लोपः इत्यनेन लोपः इकारः
उच्चारणार्थं वकारः अवशिष्यते वेरपृक्तस्य इत्यनेन अपृक्तवकारस्य लोपः भवति च्वी इति प्रत्ययस्य सर्वापहारः लोपः भवति अयं प्रत्ययः तद्धितान्तत्वात् च्वेन्तस्य कृत्तद्धितसमासाश्च इति सूत्रेण प्रातिपदिकसंज्ञा जायते तत्पश्चात् सुपो धातु प्रातिपदिकयोः इति सूत्रेण अम् इति विभक्तिप्रत्ययस्य लुक् भवति शुक्लयोगः क्रूयोगः त्वा अस्य च्वौ इति सूत्रेण अवर्णान्तस्य अङ्गस्य च्वौ परतः इकारादेशो भवति शुक्लयोगः ईयोगः क्रूयोगः त्वा इति भवति ऊर्यादि च्वी डाचश्च इति सूत्रेण च्वी प्रत्ययान्तस्य निपातसंज्ञा भवति तत्पश्चात् स्वरादिनिपातम् अव्ययम् इत्यनेन अव्ययसंज्ञा च भवति ऊर्यादि क्षम्यताम् ऊर्यादि च्वी डाचश्च इति सूत्रेण च्वेन्तस्य शुक्ली इति शब्दस्य गतिसंज्ञा भवति इति कारणेन कुगतिप्रादयः इति सूत्रेण नित्यसमासः जायते तत्पश्चात् समासेनैपूर्वे त्वो इति सूत्रेण त्वा इत्यस्य स्थाने लबादेशः भवति शुक्लीयोगः क्रूयोगः लप् शुक्ली इत्यनेन शुक्लीयोगः क्रूयोगः या तत्र लप् प्रत्ययस्य यकारः एव अवशिष्यते ह्रस्वस्य पिति कृति तुक् इत्यनेन ह्रस्ववर्णस्य तुगागमः भवति क्षम्यताम् तुगागमः भवति कृत् संज्ञके पित् प्रत्यये परे शुक्ली योगः क्रूयोगः तुक् योगः या शुक्ली योगः क्रूयोगः तुक् इत्यस्य तकारः अवशिष्यते ता योगः या शुक्लीकृत्य इति प्रातिपदिकं भवति शुक्लीकृत्य इति शब्दः अव्ययसंज्ञकः इति कृत्वा तस्मात् सुबुत्पत्तिः भवति अनन्तरं सुपः लुक् भवति अव्ययात् आप्सुपः इत्यनेन सूत्रेण अव्ययात् आप्सुपः इत्यनेन सूत्रेण अव्ययात् परस्य आप्रत्ययानां सुप्रत्ययानां च लुक् भवति तत्र किमपि वदनीयं वा भगिनि वदनीयम् इति नास्ति अवगतं खलु प्रकृति प्रक्रिया अवगतम् तावदेव प्रक्रिया एव श्रीप्रत्ययस्य सर्वापहारलोपः भगिनी किञ्चित् म्यूट् करोतु प्रतिध्वनिः तत्र शुक्लयोगः अम्योगः च्वीयोगः कृ योगः त्वा तत्र कृ धातोः योगः अस्ति शुक्ल इति विकारवाची शब्दः तर्हि तस्मिन् वाक्ये अम् इति प्रत्ययः अपि अस्ति कर्मपदम् अस्ति इति कृत्वा अम् प्रत्ययः तर्हि प्रत्ययस्य सुपोधातुप्रातिपदिकयोः इत्यनेन विभक्तिप्रत्ययस्य लोपः शुक्लयोगः च्वीयोगः कृयोगः त्वा तर्हि च्वी प्रत्यये केवलं वकारः अवशिष्यते चुटु अनन्तरम् इकारः उच्चारणार्थः वकारः अवशिष्यते वकारस्य वेरपृक्तस्य इत्यनेन लोपः सम्पूर्णतया लोपः शुक्लयोगः कृयोगः त्वा तर्हि शुक्ल इति कृयोगः त्वा इति प्रसङ्गे तत्र समासः वर्तते इति कृत्वा गतिसमासः वर्तते इति कृत्वा तत्र समासे नये पूर्वोत्व ल्यप् इत्यनेन त्वस्थाने ल्यबादेशः शुक्लयोगः कृयोगः इदानीं शुक्ल इत्यस्य इदानीं दीर्घत्वं तत्र जायते शुक्लस्य अस्य च्वौ इत्यनेन अवर्णान्तस्य च्वौ परतः इकारादेशः अतः शुक्ली योगः कृयोगः ल्यप् तत्र तुगागमः भवति कृ इति ह्रस्वस्य तुकागमः कृयोगः तुकागमः शुक्लीकृत्य इति रूपं लभ्यते शुक्लीकृत्य इति अव्ययम् अस्ति इति स्मर्तव्यं शुक्लीकृत्य इति अव्ययम् अस्ति कथम् अव्ययत्वं प्राप्तम् इति चेत् ऊर्यादिच्वीडाचश्च इति सूत्रं निपात अधिकारे अस्ति अतः च्वी प्रत्यान्तशब्दः निपातसंज्ञकः अस्ति इति कृत्वा स्वरादिनिपातम् अव्ययम् इत्यनेन अव्ययत्वमपि प्राप्यते अतः शुक्लीकृत्य इति अव्ययम् इति कृत्वा इदानीं तत्र सुब् उत्पत्तिः भवति सुब् उत्पत्तिः इति यदा भवति तदानीम् अव्ययात् आप्सुपः इत्यनेन सुपः लोपः अतः शुक्लीकृत्य इति अव्ययं लभ्यते
इति सारांशरूपेण वक्तव्यं तावदेव। तत्र ल्यबन्तमपि अव्ययमेव अस्ति किल भगिनि, तत्र ल्यप् इति विधानात् अपि अव्ययं प्राप्नोति खलु। आमां, शुक्ली इति पदमपि अव्ययम् कृत्य इति अव्ययम् इति कृत्वा द्वयमपि अव्ययम् इति कृत्वा यत् समस्तपदं लब्धं तदपि अव्ययम्, अतः तत्र अव्ययताप्सुपः इत्यनेन लोपः, सुपः लोपः। भगिनि सामान्यप्रसङ्गे अस्ति स्वी इत्यस्य ऊर्यादिसूत्रेण डाचश्च इति सूत्रेण सी प्रत्ययस्य अव्ययत्वं खलु। यत्र प्रत्ययः प्रत्ययग्रहणे तदन्तग्राह्यः श्वी प्रत्ययान्तस्य अव्ययत्वम्। अस्तु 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 तर्हि एवं तस्य अव्ययत्वं भवति चेत् तत्र प्रक्रियायां किं प्रयोजनं, यतोहि इक्त्वा प्रत्ययस्य त्वातोऽसुन् कुसुनः इति सूत्रेण अव्ययत्वं भवति, तेन सुप् इत्यस्य लुक्। इदानीं स्वी प्रत्ययस्य अव्ययत्वम् अस्ति इति कृत्वा प्रक्रियायां किं प्रयोजनम्, अत्र तस्य प्रयोगः अस्ति वा इति न प्रत्ययस्य प्रयोजनं किम् इति चेत् रूपसिद्ध्यर्थमेव प्रत्ययः, अपि च तदा तादृशभावः अस्ति इति प्रत्ययस्य रूपसिद्धौ प्रयोजनम् अस्ति तु अव्ययत्वं किमर्थमिति वा, अत्र तु प्रायः करोति चुक्ली करोति तत्र प्रायः अव्ययत्वं तस्य अपेक्षितं स्यात्। शुक्ली करोति इत्यत्र अव्ययत्वं तत्र किं प्रयोजनं, यतोहि अत्र अन्यरूपाणि न सन्ति खलु, एकमेव रूपम् अस्ति। अव्ययत्वस्य किं प्रयोजनम् इत्युक्ते तत्र सर्वेषु विभक्तिषु एकमेव रूपं, तदेव प्रयोजनम्। अत्र समासप्रसङ्गे तस्य महत्त्वं नास्ति इति भाति। समासप्रसङ्गे तस्य महत्त्वं नास्ति इत्युक्ते समग्रतया तत्र अव्ययम् अस्ति इति कृत्वा अव्ययताप्सुपः इत्यनेन लोपः। इत्युक्ते शुक्ली इति पदम् अव्ययं नास्ति, केवलं कृत्य इति पदम् अव्ययम् अस्ति चेत् तदानीं समासः किं भवति इत्यत्र प्रश्नः भवति। पूर्वपदम् अव्ययं नास्ति, उत्तरपदम् अव्ययम् इति वदति चेत् तदानीं समस्तपदं किम् इति प्रश्नः भवति। तदर्थं किमपि वक्तव्यं, तत्र समस्तपदमपि अव्ययं भवति इति किमपि वक्तव्यं भवति। यदि च्वी प्रत्यान्तशब्दः एव अव्ययम् इति वयं वदामः तदानीं किमपि वक्तव्यं नास्ति, पूर्वपदम् उत्तरपदं द्वयमपि अव्ययं चेत् समस्तपदमपि अव्ययम्। अत्र तत्पुरुषः किं परवल्लिङ्गं तत्पुरुषयोः एवं तत्र तादागारीकृत्या वक्तुं शक्नुमः वा? समस्तपदस्य लिङ्गम् उत्तरपदस्य लिङ्गं भवेत्, उत्तरपदस्य लिङ्गं भवेत्, अतः कृत्य इति शब्दस्य अव्ययत्वम् अस्ति, अतः तत् सम्पूर्णपदस्य अव्ययत्वम् इति कथं वक्तुं शक्नुमः? लिङ्गस्य विषये एव उक्तं खलु, अव्ययत्वं लिङ्गं नास्ति, कृत्य इति शब्दस्य लिङ्गं नास्ति, अलिङ्गाः इति कृत्वा तत्र परवलिङ्गतत्पुरुषयोः इत्यस्य प्रसङ्गः नास्ति अत्र खलु। अत्र लिङ्गस्य विषये नास्ति। अस्तु, मम अवगमनम्। इदानीम् अस्तु, मम अवगच्छामि इदानीम्। अत्र अस्तु, द्वयोः पदयोः अव्ययत्वात् सम्पूर्णसमस्तपदस्य अव्ययत्वम् इति अस्ति। अस्तु, धन्यवादः। अस्तु, तर्हि अत्र स्थगनं कुर्मः, समयः अतीतः, क्षन्तव्यं। तर्हि इतः अग्रे सरामः भगिनि। धन्यवादः। तदात्मनाभावः इत्यत्र तत् शब्देन विकारः परामृश्यते। अहं श्रुतवती न्यायवर्गे व्याप्तिः अपि च पक्षधर्मता अस्ति चेत् तत्तु भिन्नं। परामर्शः इति पारिभाषिकशब्दः न्याये, अत्र परामृश्यते इत्युक्ते इङ्गितम् अस्ति इत्यर्थः। ओ अस्तु अस्तु, दट्स् ओके। अस्तु भगिनि, परामर्शः इति भिन्नम् अस्ति, तद् न्याय। अस्तु अस्तु अस्तु, ओके ओके, धन्यवादः भगिनि। अस्तु, धन्यवादः। धन्यवादः भगिनि, नमस्कारः। धन्यवादः भगिनि, नमस्कारः।
नमस्कारः भगिनी उमा भगिनी